ेवम् समाधिस्थमूर्तिं भजे ज्ञानदेवम् सदा पण्ढरीनाथ पादाब्जभृङ्गम् निवृत्तेश्वरानुग्रहात् प्राप्तत्त्वम् महेन्द्रायणी तीरभूमौ वसन्तम् महेन्द्रायणी तीरभूमौ वसन्तं समाधिस्थमूर्तिम् धिस्थमूर्तिं भजे ज्ञानदेवम् समाधिस्थमूर्तिं भजे ज्ञानदेवम् रणे कृष्ण बिभत् सुसंवादभूतो गीतार्थबोधाय ज्ञानेश्वरी वै कृतिर्निर्मितायेन च प्राकृतोमितायेन च प्राकृतोक्त्या समाधिस्थमोतिम् समाधिस्थमोतिम् भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानम् समाधिस्थ मूर्तिं भजे ज्ञानदेवम् चिराभ्याससंयोगसिद्धेर्बलाढ्यो बृहद् व्याघ्रशायी महाञ्चाङ्गदेवः निरीक्षाग्रकुड्यागतं वीतगर्वः निरीक्षाग्रकुड्यागतं व्रीतगर्वः समाधिस्थमूर्तिम् धिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेव तीर्थयात्रामिषेणेति ती नीत्वा, तीर्थ ती नीत्वा। स्वसंवेद्यतत्त्वं न जानासि विष्णोः जाना विष्णो। ततः प्रेषितः खेचरन् नाम देवः ततः प्रेषितः खेचरन् नामेव समाधिस्थमूर्ति भज ज्ञानदेवम् समाधिस्थमूर्तिं भज ज्ञानदेवम् समाधिस्थ स्थ भजे अजे ज्ञानदेवं समाधिस्थ मूर्तिम् अजे ज्ञानदेवं समाधिस्थ मूर्तिं अजे ज्ञान समाधिस्थ मूर्तिं कलावज्ञीवोद्धराथावतारम् कलाङ्काङ्कतेजोऽधिकामोदिवक्त्रम् कामोदिवक्त्रम् खलानिशवादापलोदार्हदीक्षम् ीशवादापनोदार्हदीक्षम् समाधिस्थ मूर्तिम् समाधिस्थ मूर्तिं भजे ज्ञानदेवम् समाधिस्थ भजे ज्ञानदेवम् ङ्कापुरीरं सिंहासनस्थम् पदाम्भोजते जस्फुरदिक्प्रदेशम् विधेन्द्रादिदेवैः सदा स्तूयमानम्

तिम्भजे ज्ञानदेवम् गदाशङ्खचक्रादिविर्भाविताङ्गम् चिदानन्दसंलक्ष्य नाट्यस्वरूपम् यमाद्यष्टभेदाङ्गयोगप्रवीणं यमाद्यष्टभेदाङ्गयोगप्रवीणम् समाधिस्थमूर्तिं समाधिस्थमूर्तिं भजे ज्ञानदेवं समाधिस्थमूर्तिं भजे ज्ञानदेवम् स्य वक्त्राुतिम् पाठयन्तम् प्रतिष्ठा